आता छोटी आरती होईल, त्यानंतर दर्शनासाठी भक्तांना सोडण्यात येईल। अभी छोटी आरती होगी, उसके बाद दर्शन के लिए छोड़ा जाएगा। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। बृहस्पते आदि अदरजो आरेहाद्विमदभिवात करतो मज्जनेको जद्दीदयत्थवसरेतवरजात तत्समान सूत्रमेनान्देहि चितराम। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सकल पूजा परिपूर्णारति गन्धाक्षत पुष्पैः सम्पूज्य वनस्पति रसोदभूतो गन्धादयो गन्धमुत्तम अग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। सज्जं च वरति संयुक्तं वह्निना योजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरावह। धूपमग्राहपयामि दीपं दर्शयामि। चतुष्कोणमण्डलोपरि नैवेद्यपात्रं निधाय नैवेद्यं गृह्यतां देव भक्तिमेह चलां करो। ईप्सितं मे वरं देहि परात्रे च परां करो। नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे नमः। मध्ये वाणीं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे नमः। हस्तमुख प्रक्षालनं समर्पयामि। क्रोधवर्तनार्थे चन्दनं समर्पयामि। अथ मङ्गलारारतिक्यदीपं दर्शयामि। शिरडी माझे पंढरपूर साई बाबा रमावार बाबा रमावार साई बाबा रमावार। भक्ती चंद्र भागा भाव पुंड।